सवीक्षमानस्तत्रस्तः मार्गमारुह्यमैथिलीम् अवेक्षमानश्च महीं सर्वां तामन्ववैक्षदा सन्तानकलताभिश्च पादभैरुपशोभितां दिव्यगन्धरसोपेतां सर्वतः समलङ्कृतां तां सनन्दनसङ्कासां मृगपक्षिभिरावृतां हर्म्यप्रासादसम्पादां कोकिलाकुलनिस्वनां काञ्चनोत्फलपद्माभिः वाबीभिरुपशोभितां बह्वासनसुखोपेतां बहुभूमिगृहायुतां सर्वर्तुकुसुमैरम्यां बलवद्भिश्च पादपैः पुष्पिनाथामशोकानां प्रदां प्रदीप्तामिव तद्रस्तः मारुतिः समदैक्षत निष्पत्रशाकां विहकैः क्रियमाणामिवास्कृत् विनिष्पतद्विसदस्सः चित्रैः पुष्पावदंसकैः आमूलपुष्पनिचितैः रसोगैः शोकनाशनैः पुष्पभारादिभारैश्च स्पृशत्पिरिव मेधिनीं कर्णिकारैः कुसुमितैः किंसुकैश्च सुपुष्पितैः प्रदीप्तैव सर्वतः भुन्नाकासप्तवर्णाश्च चम्पकोत्तालकास्तदा विवृद्धमूला बहवः शोभन्ते स्म सुपुष्पिताः सादकुम्भनिभा केचित् केचिदग्निशिवोपमाः नीलाञ्जननिभा केचित् तत्राशोकासहस्रशः नन्दनं विविधोद्यान चित्रं चैत्राददं यदा दिव्यं रम्यं श्रियावृतं द्वितीयेमिव शाकासं पुष्पज्योतिर्गणायुतं पुष्परत्नसदैश्चित्रं पञ्चमं सागरं यदा सवर्तपुष्पं हेतेच्छं नानानिनादैरुदर्भिः द्वितीयं गन्धमादनम् अशोकवनिकायां तु तस्यां वानरपुङ्गवः सददर्शाविदूरस्थं चैत्यप्रासादमुश्रितं मध्ये स्तम्भसहस्रेण द्योतमानमिव श्रिया विमलं प्रांशुभावद्वा दुर्लिगन्धमिवास्मरं ततो मलिनसंवीतां राक्षसीभिः समावृतम् उपवासकृशां दीनां विश्वसन्तीं पुनः पुनः ददर्श शुक्लपक्षादौ चन्द्रलेखामिवामलां मन्दं प्रख्यायमानेन रूपेण रुचिरप्रभां विनत्तां धूमजालेन शिखामिव विभावसोः पीतेनैकेन संवीतां क्लिष्टेनोत्तमवाससा सभङ्गामनलङ्कारं विपद्मानिव पद्मिनीं व्रीडितां दुःखसन्तप्तां परिम्लानां तपस्विनीं ग्रहेणाङ्कारकेणेव पीडितामिव रोहिणीम् अश्रुपूर्णमुखीं दीनां कृशां पश्यन्तीं राक्षसीनं स्वगनेन मृदीनां श्वगनामिवृतामिव नीलनागाभयामेन्या नीलकण्ठकलैकया नीलया वीरदापाये वरराज्यमहीमिवा स्वहं दुःखसन्तप्तां व्यसनां नाकमोहितां तां समीक्ष्य विशालाक्षी अधिकं मलिनां कृशां तर्कयामास सीतेति
कारणैरुपपादिभिः ह्रियमाणा तदा तेन रक्षसा कामरूपिणा यथा रूपा हि दृष्टा वै तदा रूपेयमङ्गना पूर्णचन्द्राननां सुभ्रुं चारुवृद्धवयोधरां कुर्वन्तीं प्रभयां देवीं सर्वादिशः तां नीलकेशिं बिम्बोष्टीं सुमध्यां सुप्रतिष्ठितां सीतां पद्मप्रह्लासाक्षीं मन्मथस्य रतिं यदा इष्टां सर्वस्य जगतः पूर्णचन्द्रप्रभामिव भूमौ सुधनुमासीनां नियतामिव भावसीं निःश्वासबहुलां भीरुं भुजगेन्द्रवधूमिव शोकजालेन महदा विदधेन न राजनीं संस्कृतजालेन सिकामिव विभावसे तां स्मृतिमिव संदिग्धां वृद्धिं निपतितामिव विहतामिव च श्रद्धा मासां प्रतिहतामिव सोपसर्गां यदा सिद्धिं बुद्धिं सकलुषामिव अभूतेनास्मवादेन कीर्तिं निपतितामिव रामोपरोधव्यदितां रक्षो हरणकर्षिताम् अपलां मृगसापाक्षीं वीक्षमाणां ततस्ततः बाष्पाम्बुपरिपूर्णेन कृष्णवक्राक्षिवक्ष्मः वदनेनास्प्रसन्नेन निःश्वसन्तीं पुनः पुनः मलपङ्कधरां दीनां मण्डनार्हाममण्डितां प्रभां नक्षत्रराजस्य कालमेघैरिवावृतां तस्य सन्दिहे बुद्धे मुहुः सीतां निरीक्ष्यतु विद्यां प्रसिद्धिलामिव दुःखेन बुभुते सीतां हनुमाननलङ्कृतां संस्कारेण सुदाहीनां वाचमर्दान्तरां गतां तां समीक्ष्य विशालाक्षीं राजपुत्रीमनिन्दितां दर्शयामास सीतेति कारणैरुपवादिभिः वैदेह्या याचिनासेषु तदा रामोऽन्वकीर्तयत् धान्याभरणजालानि साकाशोऽभिज्ञलक्षयत् सुकृतौ कर्णवेष्टौ च स्वदंष्ट्रौ च सुसंस्थितौ मणिविद्रुमचित्राणि हस्तेष्वाभरणानि च श्यामानि शिरयुद्धत्वात् तदा संस्थादनमान्धि च धान्ये वैतानि यानि रामोऽन्वकीर्तयत् तत्र यान्यवहीनानि धान्यहं नोपलक्षये यान्यस्यानावहीनानि तानि नामानि न संशयः भीतं कनकपट्टाभं स्रस्तं तत्त्वसनं शुभम् उत्तरेयं न कासक्तं तदा दृष्टं प्लवङ्गमः भूषणानि च मुख्यानि दृष्टानि धरणीतले अनयैवापवित्तानि स्वनवन्ति महान्ति च इदं शिरगृहीतत्वात् वसनं क्लिष्टवत्थरं तदा श्रीनूनं तद्वर्णं तदा श्रीमद्यदेतरत् इयं कनकवर्णाङ्गी रामस्य महिषी प्रिया प्रणष्टाभिसदीयास्य मनसो न प्रणश्यति इयं सा यत्कृते रामः चतुर्भिः परिगव्यते कारुण्येनादृशंसेन शोकेन मदनेन च स्त्रीप्रणष्टेदि कारुण्यात् आश्रितेभ्यां संशयत् पत्नी नष्टेति शोकेन प्रियेति मदनेन च अस्या देव्या यथा रूपम् अङ्गप्रत्यङ्गसौष्ठवं रामस्य च यदा रूपं तस्येयमसिते क्षणा अस्या देव्या मनस्तैस्मिन् तस्य चास्यां प्रतिष्ठितं तेनेयं स च धर्मात्मा
मुहूर्तममजीवति दुष्करं हीनो यतनया प्रभुः धारयत्यात्मनो न सोगेनावसीतति दुष्करं विना ययि मां मत्तकाशिनीं सीतां विना मुहूर्तम् अभिजीवति एवं सीतां तदा दृष्ट्वा हृष्टः पवनसम्भवः जगाम मनसा रामं प्रशंस सततं प्रभुम् एवं सीतां तदा दृष्ट्वा हृष्टः पवनसम्भवः जगाम मनसा रामं प्रशंस सततं प्रभुम् रामभद्रमहेश्वास रघुवीरनृपोत्तम भोदशास्यान्तकास्माकं तस्मान् देहि श्रियन्ते इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 15 सर्गः।